अभिवादये अहमस्मि लता। अत्र भवतां स्वागतम् एतस्मिन् डीडी न्यूज़ वार्ता प्रसारणे। अथ प्रमुखाः वार्ताः। प्रधानमन्त्री नरेन्द्र मोदी अद्य मैरीटाइम लीडर्स कॉन्क्लेव इत्येतत् सम्मेलनं सम्बोधयेत्। ग्लोबल मैरीटाइम इत्येतस्य सम्मेलनस्य कार्यकारी प्रमुखाणां मञ्चस्य अपि कुर्यात् असौ अध्यक्षताम्। भीषण चक्रवातस्य मोन्था इत्येतस्य प्रभावः शिथिलः। प्रातःकालं यावत् ओडिशा तटं प्राप्नुयात् इति संभावना। प्रभावितेषु स्थलेषु अनारतं जायमाना अस्ति तीव्रा वृष्टिः। तावत् प्रशासनेन कृतं साहाय्योद्धारकार्याणां व्यवस्थापरं कार्यम्। बिहारराज्ये निर्वाचनप्रचारः चरमस्तरं स्पृशति। अमित शाहः, राजनाथ सिंहः, योगी आदित्यनाथः अथ नीतीशकुमारः राज्ये जनसभाः समाचरेयुः। तत्रैव राहुल गान्धेः, तेजस्वी यादवस्य अपि अद्य संयुक्त जनसभाः भवेयुः इति अनुमीयमानम्। इस्राएल देशस्य प्रधानमन्त्रिणः बेंजामिन नेतन्याहू इत्येतस्य रक्षाबलेभ्यः आदेशः। गाजा पट्टी इति स्थले तत्काल प्रभावेण शक्तिशाल्याक्रमणं कुर्वन्तु सैनिकाः। उक्तवान् हमास समूहस्य पुनः संघर्षविरामोल्लङ्घन निर्णयार्थं प्रदास्यते यथावश्यकं प्रत्युत्तरम्। क्रीडावार्तायां कैनबरा क्रीडाङ्गणे भारत ऑस्ट्रेलिया मध्ये पञ्चस्पर्धा समन्वितायाः T20 इति क्रिकेट क्रीडा श्रृङ्खलायाः स्पर्धा अद्य आरभते। प्रथमस्पर्धायां भारतीयदलस्य भवेत् विजयप्रयासः। इदानीं वार्ताः विस्तरेण। प्रधानमन्त्री नरेन्द्र मोदी अद्य मुम्बई यात्रायां गच्छेत्। तत्र असौ सायङ्काले आयोज्यमाने ऐषमः इंडिया मैरीटाइम वीक इत्यत्र मैरीटाइम लीडर्स कॉन्क्लेव इत्येतत् सम्मेलनं सम्बोधयेत्। सममेव प्रधानमन्त्री मोदी तत्र ग्लोबल मैरीटाइम इत्येतस्य सम्मेलनस्य कार्यकारी प्रमुखाणां मञ्चस्य अपि अध्यक्षतां कुर्यात्। अवधेयं यत् ग्लोबल मैरीटाइम CEO फोरम इत्येतस्य मञ्चे वैश्विक सामुद्रिक समवायानां कार्यकारी प्रमुखाः, प्रमुखनिवेशकाः, नीतिनिर्मातारः, नवाचारकाः, अन्ताराष्ट्रिय सहभागिनः च वैश्विक सामुद्रिक प्रणाल्याः भविष्ये चर्चां करिष्यन्ति। अक्टोबर मासान्तं यावत् आयोजयिष्यमाणस्य इंडिया मैरीटाइम वीक इत्येतस्य सम्मेलनस्य विषयः अस्ति महासागराणाम् एकीकरणम्, एका सामुद्रिक दृष्टिः इति। राष्ट्रपतिपदासीना द्रौपदी मुर्मुवर्या अद्य हरियाणा राज्यं प्रति गच्छेत्। तत्र अम्बाला नगरे राष्ट्रपतिपदासीना मुर्मुवर्या राफेल इत्येतस्मिन् योद्धृविमाने उड्डयनमपि कुर्यात्। इतः पूर्वं 23-अधिक-2000 एप्रिल मासस्य 8 दिनाङ्के राष्ट्रपतिवर्या असमराज्यस्य तेजपुरे वायुसेनाकेन्द्रे सुखोई 30 MKI इत्येतस्मिन् योद्धृविमाने अपि उड्डयनं कृतवती आसीत्। प्रधानमन्त्रिणः नरेन्द्र मोदिनः अध्यक्षतायां समाचरिते केन्द्रीय मन्त्रिमण्डलोपवेशने कृषकेभ्यः, केन्द्रीय कर्मचारिभ्यः च बृहत्तमः उपहारः प्रदत्तं गतः। केन्द्रीय मन्त्री अश्विनी वैष्णवः उक्तवान् यत् मन्त्रिमण्डलोपवेशने प्रशासनेन केन्द्रीय कर्मचारिभ्यः 8म वेतनायोगस्य संघटनाय अभिस्वीकृतिः प्रदत्ता। अत्र वेतनायोगस्य सम्बद्धाः प्रक्रियाः, नियमाः च निर्धारितं गताः। सबसे पहले बड़ा फैसला लिया गया 8th पे कमीशन को आज माननीय प्रधानमंत्री जी ने अप्रूव किया। 8th पे कमीशन का कॉम्पोजिशन और उसमें क्या टर्म्स ऑफ रेफरेंस रहेंगे, कितना टाइम पीरियड रहेगा, वो सारा आज अप्रूवल हुआ और ये बहुत बड़ा महत्वपूर्ण फैसला है। आपको पता है कि अभी हाल ही में जनवरी में ही इन प्रिंसिपल अप्रूवल हुआ था कि किस तरह से 8th पे कमीशन का फॉर्मेशन किया जाए और इतने कम समय में 8 सेंट्रल पे कमीशन का गठन भी कर दिया गया। केन्द्र प्रशासन पक्षतः संघटितस्य 8म वेतनायोगस्य अध्यक्षा रंजना देसाई अस्ति। एषः आयोगः 18 मासेषु स्वीयं प्रतिवेदनं प्रदास्यति इति निर्धारितमस्ति। इसके लिए काफी बड़ा कंसल्टेशन होता है
कई मंत्रालय जिनमें बड़ी संख्या में सरकारी कर्मचारी हैं सेंट्रल गवर्नमेंट के, डिफेंस हो गया, होम हो गया, रेलवे हो गया, और डीओपीटी के माध्यम से जो जॉइंट कंसल्टेटिव मैकेनिज्म है सभी यूनियंस का, सभी फेडरेशंस का, उस जेसीएम के साथ भी डिटेल्ड कंसल्टेशन होता है। करीब 50 लाख सेंट्रल गवर्नमेंट के एम्प्लॉयज़ हैं, कई राज्य सरकारों के साथ भी इसमें कंसल्टेशन किया गया और करीब करीब सभी राज्य सरकारों ने इसमें सहयोग दिया है। 18 मंथ्स के अंदर ये रिपोर्ट आएगी इसकी 8th पे कमीशन की। जस्टिस रंजना प्रकाश देसाई को इसका चेयरपर्सन बनाया गया। तत्रैव केंद्रीय मंत्री अश्विनी वैष्णवः प्रतिपादितवान् यत् केंद्रीय मंत्रिमंडलोपवेशने कृषकेभ्यः रवीत्याग इत्येतस्मै सत्राय अनेकेषु सस्येषु अतिरिक्त लाभं प्रदास्यते इत्यपि निर्णयः कृतं गतः। एतदर्थं 45,937 कोटिरूप्यकाणि अभिस्वीकृतानि सन्ति। उपराष्ट्रपतेः पदभार सम्भालनस्य अनन्तरं प्रथमं तावत् सीपी राधाकृष्णन् वर्यः निजगृहनगरं तिरुप्पुरं प्राप्तवान्। अत्रान्तरे स्थानीयनिवासिभिः भाजपादलस्य वरिष्ठाधिकारिभिः च तदीयं स्वागतं समाचरितम्। तिरुप्पुरं सम्प्राप्य उपराष्ट्रपतिः स्वतन्त्रता संग्रामस्य प्रतीकभूतस्य तिरुप्पुर कुमारन् इत्येतस्य प्रतिमायां माल्यार्पणं विधाय श्रद्धाञ्जलिं समर्पितवान्। तत्रैव सीपी राधाकृष्णन् वर्यः महात्मा गान्धेः प्रतिमायामपि पुष्पाञ्जलिं समर्पितवान्। अनन्तरं तत्र जनानाम् अभिवादनं स्वीकृत्य उपराष्ट्रपतिः उक्तवान् यत् तिरुप्पुरतः उपराष्ट्रपतित्वेन तदीयं चयनं तिरुप्पुरतमिलवासिभ्यः गर्वावहम् अस्ति। अवधेयं यत् द्विदिनात्मके स्वीये यात्रावधौ उपराष्ट्रपतिः सीपी राधाकृष्णन् वर्यः अनेकेषु कार्यक्रमेषु तत्र सहभागितां समाचरिष्यति। निर्वाचनवार्तायां बिहार विधानसभा निर्वाचनम् अभिलक्ष्य भाजपा इत्येतस्य दलस्य वरिष्ठः नेता अथ केन्द्रीय गृहमन्त्री अमित शाहः अद्य बिहार राज्ये जनसभात्रयं सम्बोधयेत्। तावत् अमित शाहः प्रथमं दरभंगा, समस्तीपुर, बेगूसराय जनपदेषु जनसभाः कुर्यात्। तत्रैव बिहार विधानसभा निर्वाचने राष्ट्रीय जनतांत्रिक संयुतेः विजयं सुनिश्चेतुम् उत्तरप्रदेशस्य मुख्यमंत्री योगी आदित्यनाथः अपि अद्यैव बिहार राज्ये प्रचारं कुर्यात्। असौ तत्र सिवान, भोजपुर, बक्सर स्थलेषु 3 जनसभाः समाचर्य निजदलानां प्रत्याशिनां समर्थने जनमतं निवेदयेत्। उत्तरप्रदेशस्य मुख्यमंत्री योगी आदित्यनाथः गतदिने 31,200तमवर्षीयायाः अयोध्या महायोजनायाः समीक्षागतम् उपवेशनं समाचरितवान्। तावत् मुख्यमंत्री योगी आदित्यनाथः कथितवान् यत् अयोध्यानगरस्य विकासप्रारूपं भव्यतायाः, आस्थायाः, आधुनिकतायाः च समन्वितं रूपं भवेत् इति। असौ तत्र निर्दिष्टवान् यत् अस्य नगरस्य विकासक्रमे सांस्कृतिकाभिज्ञानाय, धार्मिक गरिम्णे अथ पर्यावरणीय समन्वयाय सर्वोच्च प्राथमिकतां प्रदद्यात्। अवधातव्यमस्ति यत् अस्याः अयोध्या महायोजनायाः उद्देश्यम् अयोध्यायाः विश्वस्य आध्यात्मिक राजधानीत्वेन अथ वैश्विक आध्यात्मिक पर्यटनकेन्द्रत्वेनापि विकासः अस्ति। निर्वाचनायोगेन बिहार राज्यस्य अनन्तरम् अधुना इतोपि 12 संख्याकेषु राज्येषु मतदातृसूच्याः विशेषगहनपुनरीक्षणप्रक्रियार्थं घोषणा कृता अस्ति। तावत् एतां नैर्वाचनिकप्रक्रियाम् अभिलक्ष्य नैकेषु राज्येषु विरोधः जायते। अत्रान्तरे तमिलनाडुराज्ये शासनारूढं डीएमके इत्येतदलं विशेषगहनपुनरीक्षणप्रक्रियायां चर्चार्थं नवम्बर मासस्य 2 दिनाङ्के सर्वदलीयोपवेशनं समाहूतवान्। उक्तवान् च यत् SIR इत्येतस्य विरोधे विपक्षिदलीयानि सर्वाणि एव दलानि एकीकृतानि भवेयुः। तत्रैव भाजपा इत्येतस्य दलस्य अपि एतन्मध्ये वक्तव्यं समागतं यत्र भाजपा इत्येतेन दलेन कथितं यत् डीएमके, कांग्रेस, टीएमसी, समाजवादी पार्टी इत्येतानि दलानि समेत्य कानिचन राजनीतिकदलानि अवैधमतदातॄणां संरक्षणे प्रयासरतानि सन्ति इति। मोन्था इत्येषः चक्रवातः आन्ध्रप्रदेशराज्यं सम्प्राप्तः। तीव्रवायुगत्या सह
संवर्धमानस्य अस्य चक्रवातस्य प्रभावः मछलीपत्तनं कलिङ्गपत्तनम् इत्येतौ क्षेत्रौ समेत्य अनेकेषु क्षेत्रेषु दृश्यते। तावत् एतदर्थम् आन्ध्रप्रदेश तेलंगाना राज्ये समेत्य ओडिशा तमिलनाडु छत्तीसगढ़ राज्यानां प्रशासनैः सर्वविधसज्जताः कृताः सन्ति। अनुक्रमं तावत् मत्स्यजीविभ्यः आदेशः प्रदत्तः यत् ते समुद्रतटं प्रति मा गच्छेयुः इति। एतेन साकमेव स्थानीयजनाः अपि गृहे एव निवसेयुः इत्यपि सञ्चेतना प्रसारिता अस्ति। विदेशवार्तायाम् इस्राएल देशस्य प्रधानमन्त्री बेंजामिन नेतन्याहू इत्येषः गतदिने इस्राएल रक्षाबलानि समादिष्टवान् यत् ते गाजापट्टीस्थले तत्कालप्रभावेण शक्तिशाल्याक्रमणं कुर्वन्तु। सूचनानुसारम् इस्राएल देशस्य एषः पदक्षेपः हमास द्वारा पुनः क्रियमाणस्य संघर्षविरामोल्लङ्घनस्य प्रत्युत्तरे प्रदीयते। तावत् प्रधानमन्त्री कार्यालय पक्षतः प्रकाशिते वक्तव्ये कथितं गतं यत् नेतन्याहू इत्येषः शान्तिवार्तायाः कथितोल्लङ्घनप्रकरणे इस्राएल देशस्य प्रतिक्रियायां चर्चायै उपवेशनार्थं निर्देशं प्रदत्तवान् अस्ति। साम्प्रतं क्रीडावार्ता। कैनबरा क्रीडाङ्गणे भारत ऑस्ट्रेलिया मध्ये पञ्चस्पर्धा समन्वितायाः T20 इति क्रिकेट् क्रीडाशृङ्खलायाः स्पर्धा अद्य आरभते। तावत् प्रथमस्पर्धायां भारतीयदलस्य विजयस्य प्रयासः भवेत्। एतेन सहैव एतद्वार्ता संस्करणम् अधुना सम्पद्यते। अभिनववार्ताभिः सह पुनः उपस्थास्यामः। तावत् शुभं भूयात्।